अथ दुर्गा सूक्तम् ॐ जातवेदसे सुनवाम सोम मराति यतो निदहाति वेदः स न पर्षदति दुर्गाणि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्म फलेषु जुष्टाम् दुर्गां देवि गुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पुश्च पृथ्वी बहुला न उर्विभवातोकाय तनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरिताति परशी अग्ने अत्रिवन्मनसा घृणा नोऽस्माकं बोध्यविता तनूनाम् कृतनाजितगुंसह मानमुग्रमग्निगुं भुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमिड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सी स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ